आपणो राजस्थानी कल्चर एंड आर्ट में थारो फेर से स्वागत है। मैं आज थाने विष्णु सहस्त्रनाम, विष्णु जी का 1000 नाम सुनाऊंगी, तो ध्यान से थे सुनियो और वीडियो ना आगे शेयर जरूर करया करो, एक दूसरा ने पुण्य का भागीदार होगा। और पसंद आवे थाने तो एक लाइक जरूर करियो और प्यारो सो कमेंट करके बतायो। चैनल पर नया हो तो सब्सक्राइब जरूर करियो। शुरू करा। विश्व विष्णु अष्टकार भूत भव्य भवत प्रभु भूतकृत भूतभृत भाव भूतात्मा भूत भावन भूतात्मा परमात्मा मुक्तानां परमागति अव्यय पुरुषः साक्षी क्षेत्रज्ञ अक्षर योग योग विद्यां नेता प्रधान पुरुषेश्वर नरसिंह वपु श्रीमान केशव पुरुषोत्तम सर्व शर्व शिव स्थाणु भूतादि अव्यय निधि संभव भावन भर्ता प्रभव प्रभु ईश्वर स्वयंभू शंभु आदित्य पुष्कराक्ष महास्वन अनादिनिधन धाता विधाता धातुरुत्तम अप्रमेय हसीकेश पद्मनाभ अमर प्रभु विश्वकर्मा मनु त्वष्टा स्त्विष्ट स्थाविरो ध्रुव अग्रहा शाश्वत कृष्ण लोहिताक्ष परत्रदन प्रभुत स्त्री कुब्धामम पवित्र मंगलम परम ईशान प्राणदय प्राण ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भ भूगर्भ माधव मधुसूदन ईश्वर विक्रमी धन्वी मेधावी विक्रम करम अनुत्तम दुराधर्ष कृतज्ञ कृति आत्मान सुरेश शरणम सर्व विश्वरेता प्रजाभव अह संवत्सर व्याल प्रत्यय सर्वदर्शन अजय सर्वेश्वर सिद्ध सिद्धि सर्वादि अच्युत वृषाकपि अमेयात्मा सर्वयोग विनिसुतः वसुः वसुमना सत्य समात्मा ऐषम्मति समह अमोद पुंडरीकाक्ष वृषकर्मा वृषाकृति रुद्र बहुश्रीरा बभ्रु विश्वयोनि शुचिस्रवा अमृत शाश्वत स्थाणु वरा रोह महातपा सर्वग सर्वविदानु विश्वसेनः जनार्दनः वेद वेदवितः अव्यंग वेदांग वेदवित कवि लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्व्यहु चतुर्दृष्ट चतुर्भुज भ्राजिर्जिष्णु भोजनः भोक्ता सहिष्णु जगदाजी अनघ विजय जेता विश्वयोनि पुनर्वसु उपेंद्र वामन प्रांशु अमोद शुचि ऊर्जितः ऐतिन्द्र सग्रह सर्ग धृतात्मा नियम यम वेद वेदः सदायोगी वीरा माधव मधु ऐतिन्द्रिय महामाय महोत्साह महाबल महाबुद्धि महावीर्य महाशक्ति महाधुति अनिर्देश्य वपु श्रीमान अमेयात्मा महादृधक महेशवास महिभर्ता श्रीनिवास संतागति अनिरुद्ध सुरानंद गोविंद गोविंदापति मरीचि दमन हंस सुपर्ण भुजगोतम हिरण्यनाभ सुतपा पद्मनाभ प्रजापति अमृत्यु सर्वद्रक सिंह संधाता संधिमान स्थिर अजय दुर्मृष्ण शाश्वता विश्रुतात्मा सुरारिहा गुरु गुरुत्तम धामः सत्य सत्य पराक्रम निमिष एनिमिस स्त्रवगी वाचस्पतिरुदाधि अग्रणी ग्रामणी श्रीमान न्याय नेता समीर्ण सहस्त्रमूर्धा विश्वात्मा सहस्राक्ष सहस्त्रपातः आवर्त निवृत्तात्मा संवृत संप्रमर्दनः अह संवर्तकः वही अनिल धरणीधरः सुप्रसाद प्रश्नात्मा विश्वधृक विश्वभुक विभु सत्कर्ता सत्कृत साधु जय नारायण नरः असंख्य प्रमेयात्मा विशेष शिष्टकृत शुचि सिद्धार्थ सिद्ध संकल्प सिद्धिदय सिद्ध साधन वृषाहि वृषभ विष्णु वृषप्रवा वृषोदर वर्धन वृद्धमानस विविक श्रुतिसागर सुभुज दुर्धर वाग्मी महेंद्र वसुद वसु नेक रूप बहु बृहद्रूप सिपिविष्ट प्रकाशन ओजस तेजधर प्रकाशात्मा प्रतापन श्राद्ध स्पृष्टाक्षर मंत्र चंद्रांशु भास्कर धुति अमृतात्मुद्भव भानु सस्बिंदु सुरेश्वर औसत जगत सेतु सत्य धर्म पराक्रम भूत भव्य भवनाथ पवन पावन अनल कामहा कामकृत कांत काम कामप्रद युगाधिकृत युगाव्रत नेकमाय महासन अदृश्य व्यक्त रूप सहस्त्रजित अनंत जित इष्ट अविशिष्ट शिष्ट शिखंडी नहुसी व्रस क्रोधा क्रोध कृत कर्ता विश्वबाहु महीधर अच्युत प्रथित प्राण प्राणदह वास भानुजय अपानिधि। अधिष्ठान अप्रमर्त प्रतिष्ठित स्कंद स्कंधर धुर्य वरद वायुवाहन वासुदेव वृद्ध भानु आदिदेव पुरंदर अशोक तारण तार सूर सोरिस जनेश्वर अनुकूल शताव्रत पद्मी पदम निवेक्षण पद्मनाभ अरविंदाक्ष पदम गर्भ शरीर भृत महर्दि रिद्ध वृद्धात्मा महाक्ष गरुड़ ध्वज अतुल सरभ भीम समयगह हवीर हरि सर्व लक्ष्मण लक्षणे लक्ष्मीवान समितिंजय विक्षर रोहित मार्ग हेतु दामोदर सह महीधर महाभाग मेघवान अमितासन उद्भव क्षोभणम देव श्रीगर्भ परमेश्वर कर्ण कारण कर्ता विकर्ता गहन गुहम व्यवसाय व्यवस्थान संस्थान स्थानन ध्रुव परिहृदय परम स्पष्ट तुष्ट पुष्ट सुवेक्षण राम विराम विरज मार्ग नय नय अनय वीर शक्तिमंता श्रेष्ठ धर्म धर्म विद्युत्तम वैकुंठ पुरुष प्राण प्राणदह प्रणव प्रथु हिरण्य गर्भ शत्रुघ्न व्याप्तम वायु अधोक्षजह ऋतु सुदर्शन काल परमेष्टि परिग्रह संवत्सर दक्ष विश्राम विश्व दक्षिण है विस्तार स्थावर स्थाणु प्रमाण बीज व्यम अर्थ अनर्थ महाकोश महाभोग महाधनम अनिर्विष्ण स्तविष्ट अभू धर्म यूप मामख नक्षत्र नेमी नक्षत्री क्षम क्षाम शमिहन यज्ञ इज्जय महेज्य क्रतु सत्र संतागति सर्वदशी विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमं सुअर्थ सुमुख सूक्ष्म सुघोष सुखद सूर्योदय मनोहर जीत क्रोध वीर बाहु विदारण स्वाप्न स्ववसय व्यापी नेकात्मा नेक्रम कृत वत्सल वत्सी रतन गर्भ धनेश्वरम धर्म गुरु धर्म कृत धर्मित सत असत अक्षर अक्षर अविज्ञात सहस्रांशु विधाता कृत लक्षण गवस्नेमि स्तव भूत महेश्वर आदिदेव महादेव देवेश देव वृद्ध गुरु उत्तर गोप्तिर गोप्ता ज्ञान गम्यम पुरातन शरीर भूत भ्रत भोक्ता कपिंद्र भूरि दक्षिण सोमप अमृतप सोम पुरजित पुरुषोत्तम विनय जय सत्यसन दारसा सात्वंतापति जीव विनियता साक्षी मुकुंद अमित विक्रमी अम्भो निधि अंतात्मा महोदधिशय अनंतक अज महार्दय स्वभाव्य जीता मित्र प्रमोदन आनंद नंदन नंद सत्य धर्मा त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञ मेदिनीपति त्रिपद्रसाध्यक्ष महाश्रंकृतांत कृत महावराह गोविंद सुसेन कनकांगदी गुहम गंभीरम गहन गुप्त चक्र गदाधर वेदा सवांग अजित कृष्ण द्रक्ष वरुण वारुण वृक्ष पुष्कराक्ष महामना भगवान भगा नंदी वनमाली हलायुध आदित्य ज्योतिरादित्य सहिष्णु गति सत्तम सुधनवा अखंड परशु दारुण द्रविड़ प्रदम द्रिविस प्रगम सरग दरग व्यासम वाचस्पतिर्यो निज त्रिसामा सामग साम निर्वाण भेजम विस्कम संन्यास कृत समशांत निष्ठा निष्ठा शांति परायण शुभांग शांतिदय श्रेष्ठा कुमुद कुबलेश गोहितो गोपित गोप्ता वृक्ष भाक्ष वृष प्रिय अनिवृत्ति निवृत्तात्मा संक्षेपता सेम कृच्छ शिव श्रीवत्स वत्स श्रीवास श्रीपति श्रीमवतारम श्रीदास श्री सह श्रीनिवास श्रीनिधि श्री विभावन श्रीधर श्रीकर श्रेय श्रीमान लोकत्रिया श्रेय स्वंग स्वंग सतानंद नंदी ज्योतिर्गणेश्वरम विदितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय उदीर्ण सर्वचक्षु अनीस शाश्वत स्थिर भूषय भूषण भूति विशोक शोकनाशन अर्चिस्मान अर्चित कुंभ विशुदात्मा विशोधन अनिरुद्ध अप्रतिरथ प्रदुन अमित विक्रम काल नेमी निहावीर सोरी सूर जनेश्वरम त्रिलोकात्मा त्रिलोकेश केश केसिहा हरि कामदेव कामपाल कामिकांत कृतागम अनिर्देश वपु विष्णु वीर अनंत धनंजय ब्राह्मण ब्रह्मकृत ब्रह्म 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 विवर्धन ब्रह्मवित्त ब्राह्मण ब्रह्मी ब्रह्मज्ञ ब्राह्मण प्रिय महाकर्म महाकर्मा महातेज महोरग महाक्रतु महायज्ञ महायज्ञ महाहवि सत्यव्य सत्व प्रिय स्त्रोत स्तुति स्त्रोता रणप्रिय पूर्ण पूर्ण पूर्यता पुण्य पुण्य कीर्ति अनामे मनोजव तीर्थकर वसुरेता वसुप्रद वासुदेव वसु वसु सुमना हवि सदगति सत्कृति सत्ता सद्भूति सत्परायण सूरसेन यदुश्रेष्ठ सन्निवास सुयामुन भूतावास वासुदेव सर्वासुनील अनल दर्पहा द्रप्त द्रप्त दुर्धर अपराजित विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान अनेक मूर्ति अव्यक्तम सतानन एक नेक सब कह किम सतमूर्ति यतः ततः। यतः ततः पद अनुत्तम लोकबंधु लोकनाथ माधव भक्त वत्सल सुवर्ण हेमांग वरांग चन्नांगदी वीरहा वीरहा विषम शून्य धृतासी अचल चल अमानी मानद मान्य लोक स्वामी त्रिलोक धरक सुमेधा मेझ धन्य सत्य मेधा धराधर तेजो वृष धुतिधर सर्वशस्त्र भ्रंतावरम प्रग्रह निग्रह व्यग्र नेक श्रृंग गदाग्रज चतुर्मूर्ति चतुर्बाहु चतुर्व्यहु चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद एक पातः समावर्तः प्रनिव्रतात्मा दुर्जय दुर्तिकरम दुर्लभ दुर्गम दुर्गय दुरावास दुरारिहा शुभांग लोक शांग स्तुंतः तंतुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमय उद्धव सुंदर सुंदर रतनाभ सुलोचन अर्कवाज संसृंगी जयंत सर्व विजय स्वर्ण बिंदु ऐशोभ्य सर्वागी वेश्वरम महाहृदय महागरत महाव्रत महानिधि कुमुंद कुंद्र कुंद पर्जन्य पावन अनिल अमृतांश अमृतवपु सर्वज्ञ सर्वतोमुख सुलभ सुव्रत सिद्ध शत्रुजित शत्रुतापनम नैग्रोधन उदुम्बर अश्वत्थ चाणुरांद्र निषूदन सहस्रासी सप्चिभ्यम सप्तेदा सप्तवाहना मूर्ति अनग अचिंत्य भयकृत भयनाशन अणुवृहत कृश स्थूल गुणभृत निर्गुण महान अधृत स्वधृत स्वास्य प्रांगवंश वंशवर्धन भार भृत कथित योगी योगी सर्वकामदह आश्रम शमन श्याम सुपर्णम वायुवाहन धनुर्धर धनुर्वेद दंड दमिता दमह अपराजिता सर्वसह नियता अनियम यम सत्वात् सत्वान सात्विकम सत्य सत्यम धर्म परायण अभिप्रिय प्रियारह अहम प्रियकृत प्रीतिवर्धनम विहाय संक्तिर्ज्योति सुरुचि हुत बुक विभु रवि विरोचन सूर्य सविता रवि लोचनम अनंत हुत हुक भोक्ता सुखजय नेकजय हैं अग्रज है अनिल विष्णु सदा मर्सी लोकाधिष्ठान अभ्रत सनात सनातन सनातनम कपिल कपि अव्यय स्वस्ति स्वस्ति कृत स्वस्ति स्वस्ति भुक स्वस्ति दक्षिण रौद्र कुंडली चक्री विक्रमी ऊर्जित शासन है शब्दातिक शब्द सह शिशिर सर्वरीकर अक्रूर पेशल दक्ष दक्षिण है क्षमिणावरम विद्युत्तम वीतभयम पुण्य स्वर्ण कीर्तन उतारण है दुष्कृतिहा पुण्य दुख सुपनासन वीरहा रक्षण संत जीवन है पर्यवस्थित है अनंत रूप अनंत श्री जीत मनु भयाप है चतुरस्त्र गंभीरात्मा विदिश व्यादिशह दिशह अनादि भूर्भुव लक्ष्मी सुवीर रुचिरांगद जनन जन्म जन्मादि भीम भीम पराक्रम आधार नीलय धाता पुष्पहास प्रजाग्रह ऊर्ध्वग सत्पताचार प्राणदय प्रणव पण प्रमाण प्राण नील्य प्राणभृत प्राण जीवन तत्व तत्ववित है एकात्मा जन्म मृत्यु जरातिक भूर्भुव स्वस्त्रु तारह स पिता पर पितामह यज्ञ यज्ञपति यज्ञ यज्ञांग यज्ञवाहन यज्ञ भृद यज्ञ कृद यज्ञ यज्ञ भुक यज्ञ साधन यज्ञांत कृत यज्ञ गुहम अनंत अनन्म अनंद आत्मयोनि स्वजातम बेखान साम गायन है देवकी नंदन स्त्रिष्टा क्षितिश पापनाशन है शंख व्रत नंद की चक्री सारंग धनवा गदाधरंग रथांग पाणी ऐक्षोभ्य सर्व प्रेरणायुध 1000 नाम विष्णु जी के पूर्ण हुए। तो बोलो विष्णु भगवान की जय।